नमो नमः मम नाम विश्वासः इति इदानीम् अहं मम कार्यालये अस्मि एतद् वस्त्रं पश्यतः किमर्थं धरन् अस्मि अद्य अहं अत्र फास्टर् सिटि इत्यत्र उपनगरं वर्तते तत्र एका हिन्दुस्वयंसेवकसङ्घस्य शाखा वर्तते तत्र किं कुर्वन्ति जनाः स्वस्वशिशूनां च पुत्रान् पुत्रीं च आनीय तेषु हिन्दुसंस्कृतिं कथञ्चित् पूरयितुं प्रयतन्ति तत्र गते मया एवं चिन्तिता किं चिन्तिता इति इदानीम् अद्यतन इदानीन्तन चलच्चित्रस्य विषयः पश्यामः पादपं वृक्षः इत्युक्ते भवन्तः जानन्ति खलु तत् पश्यथ तत् पादपं पादपस्य मूलं भवति पादपस्य मूलं भवति किमर्थं मूलेन पादपं पोषणं स्वीकरोति भूमेः खलु भूमेः मूलात् मूलेन पोषणं स्वीकरोति तथैव मनुष्याः अपि इति अहं चिन्तयामि कथम् इत्युक्ते मनुष्याणामपि मूलः भवति कथं भवति उदाहरणाय मम मूलः भवन्तः जानन्ति मम मह्यं दृष्ट्वा एव भवन्तः जानीयुः मम मूलस्तु हिन्दुसंस्कृत्यां श्रीवैष्णवसम्प्रदाये वर्तते इति तथैव किं तस्य मूलस्य प्रयोजनं वर्तते उत न प्रयोजनं वर्तते उत न मम मतस्तु अनेकानामपि एषः एव मतः यत् एतेषां मूलानाम् अपि किमपि मूल्यं वर्तते किमपि उपयोगः वर्तते इति यथा पादपं पोषणं प्राप्नोति भूमे मूलेन अहमपि मम मूलात् पोषणं प्राप्नोमि कीदृशं पोषणं मम पूर्वजैः सह आप्तिम् अनुभवामि तेभ्यः स्फूर्तिं प्राप्नोमि तथा महाविप्रेभ्यः च क्षत्रियेभ्यः वा वणिक्भ्यः वा शूद्रेभ्यः अपि अथवा निषादेभ्यः अपि अहं मम जनेभ्यः स्फूर्तिं प्राप्नोमि इदानीन्तनकार्येषु कौशलाय च प्रोत्साहनाय इत्यादिभ्यः खलु एवम् अहमपि मम मूलेभ्यः पोषणं स्वीकरोमि मूलः मूलं नपुंसकलिङ्गं खलु मूलं कुत्र स्थापितव्यम् एतत्तु प्रश्नः वर्तते केषाञ्चन मतः वर्तते उदाहरणाय प्रायेण मम भगिनीपते ईदृशं मतः वर्तते यत् अस्माकं हिन्दुधर्मः वा किमपि स्यात् तत्तु मूढधर्मः प्राचीनकालीनः इदानीन्तनेभ्यः व्यर्थः क्षिप्तव्यः धिक्कर्तव्यः इति मतः तेषां परन्तु मम एतस्मिन् मते सम्मतिः नास्ति मम मतः भिन्नः अस्ति मम मतः तु अस्ति मम संस्कृतेः बहु उत्कृष्टं मूल्यं वर्तते तत्र मह्यं मूलस्थापनं बहु लाभाय भवति किमर्थं चेत् भवन्तः पश्यन्तु मरुभूमेः पादपं स्वीकृत्य भवन्तः कावेरीतटे स्थापयन्ति चेत् किं तस्य समृद्धिः भवेत् न इति सर्वे जानन्ति किमर्थं चेत् तस्य मरुभूमिपादपस्य पूर्वजाः ते मरुभूमौ वसन्तः तत्रैव कथं पोषणं प्राप्तव्यं किं पोषणमस्ति किं हिताय अस्ति किम् अहिताय अस्ति इति विवेकं बहु प्रयोगैः प्राप्तवन्तः तथैव यत् वने स्थितं पादपं
तस्यापि मरुभूमौ समृद्धिः न साध्यं किमर्थं चेत् तस्य पूर्वजाः अपि पूर्व तेषां प्रयोगैः एतम् ईदृशं ज्ञानं प्राप्तवन्तः यत् एतत् पोषणं हिताय एतत् अहिताय इति एवं मूलरहितः कोऽपि नास्ति यथा मूलरहितं पादपं नास्ति मूलरहितः मनुष्यः नास्ति भवन्तः यदि वदन्ति चेत् मह्यं विप्रमूलम् अनावश्यकं मह्यं हिन्दुधर्मः न रोचते इत्युक्ते भवन्तः स्वीकुर्वन्तः सन्ति मह्यम् आधुनिकीयं वदन्तो भवन्तः अयोवा इति राज्ये वसन्तः सन्ति तत्र ओ मह्यम् अयोवा संस्कृतिः रोचते मम परिवेशीणां संस्कृतिः रोचते तत्रैव मम अपत्यानां मूलं भवेत् मूलानि भवेयुः इति भवन्तः वदन्तः सन्ति यद्यपि भवन्तः न अङ्गीकुर्युः अथवा प्रत्यक् सम्यक् न द्रष्टेयुः तथापि एतद् वर्तते एव परन्तु तत्र यथा उक्तं सः एव दोषः वर्तते यथा मरुभूमिपादपं कावेरीतटेन समृद्धौ प्राप्नोति यथा कावेरीतटीयम् अथवा चन्दनवनवनीयं यत् पादपं वृष्टिम् अपेक्षते तत् पादपं मरुभूमौ मरणं गच्छति अथवा समृद्धिं न प्राप्नोति तथैव अस्माकमपि मनुष्यपादपानां स्थितिः इति मन्ये अतः स्वसंस्कृतौ मूलस्थापनम् उत्तमम् इति मन्ये तस्मिन्नपि विशेषः वर्तते एतत्तु एकं कारणम् इदानीम् एतत् सर्वं किमर्थं वदन् अस्मि पादपमनुष्ययोः तोलनं किमर्थं कुर्वन् अस्मि मनुष्यः पादपसदृशं तस्य मूलानि वर्तन्ते तस्यापि मूलैः पोषणप्राप्तिः भवति इति अहं वदन् अस्मि किमर्थम् अहं तु प्रारम्भं कृतवान् अहं कश्चन स्वयंसेवकसङ्घस्य शाखां गतवान् तत्र एतत् दृष्टवान् एषाश्चिन्ता गता इति एतत्तु मम चिन्तायाः प्रथमभागः तेषां मम च सम्मतिः वर्तते एतत्तु एकं भागम् अन्यमपि वर्तते सम्मतिः अस्माकं यत् सनातनधर्मे यदस्ति तत् तदुत्तमं मूलम् एव तस्मात् पोषणं वयं प्राप्तुं शक्नुमः पुष्टियुक्तं भवन्तं भवितुं शक्नुमः इति तेषामपि अभिप्रायः न केवलं स्वपूर्वजैः तस्य उपयोगात् च तस्मात् तेषां ज्ञानात् स्वसंस्कृत्यां तस्य श्रेष्ठता अन्यथा अपि स्यात् इति तेषां च मम चिन्तनम् अस्ति परन्तु तत्तु एकं तेषाम् अभिप्रायः स्वसंस्कृत्यां स्वपूर्वजानां संस्कृत्यां मूलं स्थापितव्यं स्व अपत्यानाम् इति तेषां विमर्शः वर्तते एवं तत्र तु एतावत्तु मम सम्मतिः अस्ति तेषां ध्येयः उत्तमः इति मम सम्मतिः अस्ति परन्तु अहं पश्यामि ते साधारणतः बहु प्रयत्नं कुर्वन्ति अहं बहु त्यागान् कुर्वन्ति परन्तु मम चिन्तनम् अस्ति बहूनां तेषां प्रयत्नं व्यर्थं गमिष्यति इति किमर्थम् इति वदामि ते संस्कृतं यद्यपि ते प्रति शाखां गच्छन्ति गृहे यथा साध्यम् आचारान् अनुसरन्ति तथापि तेषां मूलेषु गाम्भीर्यं नास्ति मूलः दृढः कुशलः अस्ति चेत् पोषणं बहु कौशलेन सुलभेन च स्वीकर्तुं शक्नोति खलु
उदाहरणाय एतत् महान् वृक्षः तस्य दीर्घः मूलः भवति तस्य तु पोषणस्वीकृति सुलभाय भवेत् परन्तु अस्य पादपस्य मूलः गभीरः न गाढः केवलम् एतावदेव मूलं गच्छति तस्मात् एव पोषणं प्राप्नोति परन्तु एवं सति मह्यं यथा वृक्षपादपयोः एवं भेदः वर्तते तथैव तत्रापि तेषु अपि ये हिन्दुसंस्कृत्यां मूलं स्थापितुम् इच्छवः सन्ति तेषु अपि संस्कृतज्ञानां दीर्घतरं मूलम् असंस्कृतज्ञानां संस्कृतज्ञानहीनानामपि गाढं मूलम् अगभीरं मूलं तेषां नास्ति इति मम चिन्तनम् अस्ति तद्विहाय मम एतदपि वर्तते चिन्तनं तेषां परन्तु अहं यद्वदन् अस्मि तत् सर्वदा तथा न केषाञ्चन बहु गभीरं मूलं वर्तते कथं यद्यपि ते संस्कृतं न जानन्ति ते आचारान् अनुसरन्ति तथा यथासाध्यं बहु गभीरम् अनूदित आङ्ग्लभाषायां वा कस्यांचित् अन्यायां भाषायाम् अनूदितान् शास्त्रान् पठन्तः इतिहासान् पठन्तः पुराणान् पठन्तः सन्तोषेण गभीरतरान् मूलान् स्थापितुं शक्नुवन्ति परन्तु तद् बहु बहु विरलं साधारणतः तथा न साधारणतः यथा अहम् उक्तवान् तेषां शास्त्रज्ञानं न वर्तते तावत् मूलं बहु गाढं भवति गभीरं न भवति तथा तेषां ये यत् संस्काराः क्रियन्ते साधारणतः तेषाम् अपत्यानि तद् न अनुसरेयुः किमर्थं चेत् तेभ्यः यद्यपि तेषां बुद्धौ वर्तते तत् भावनायां न भवति श्रद्धा न भवति तासु तेषु संस्कारेषु किमर्थं चेत् तेषां संस्कृतज्ञानं न भवति इति मम मतः अहं संस्कृतं वदामि अतः अहं मम पूर्वजैः सह आप्त्यं सामीप्यम् अनुभवामि तेभ्यः स्फूर्तिम् इत्युक्ते पोषणम् इति उक्तवान् खलु पादपस्य पोषणं भवति तथैव मम स्फूर्तिः मम पूर्वजेभ्यः अहं भार्गवः अस्मि भार्गवच्छ्यावण आप्नुवान् ओरवज्यामदज्ञपर्वान्वितः अहम् एवम् अहं मम पूर्वजैः सह आप्त्यम् अनुभोक्तुं शक्नोमि यत् तथा आप्त्यं यद्यपि ते अनूदितान् शास्त्रान् पठेयुः तदपि बहुधान् बहुविरलमेव यद्यपि ते कुर्युः तत् शास्त्राध्ययनं कुर्युः तथापि संस्कृत भाषिभिः यथा अनुभूयते स्वपूर्वज आप्ति अनुभवः तादृशम् आप्तिः पूर्वजैः सह तैः न अनुभूयते इति मम विमर्शः एवमहं तृतीयम् एतदस्ति ते शाखां गच्छन्ति दैनिकं वा साप्ताहिकं शाखां गच्छन्ति स्वपुत्रान् पुत्रीन् बलात्कारेण नयन्ति तत्र शाखायां व्यायामान् सूर्यनमस्कारान् सर्वान् कारयन्ति गीतान् गापयन्ति श्लोकान् वादयन्ति तदनन्तरम् आङ्ग्लभाषायां वा कस्यांचित् भाषायाम् अर्थमपि वादयन्ति वदन्ति च तथापि अहं पश्यामि मम चिन्तनं ऊह अस्ति यत् तेषां प्रगतिः बहु मन्दा भवेत् इति यदि तत्स्थाने ते संस्कृताध्यापनं कुर्युः तेषाम् अपत्यानां मूलस्थापने मूलवर्धने मूलभद्रीकरणे च प्रगतिः बहु वेगयुक्ता भवेत् इति मम चिन्तनम् अतः एव एतदेव अहं मृषितवान् अद्य
तत्र गत्वा तृतीयभागे मम स ऊह एव निश्चयेन तथा एव इति अहं न वक्तुं शक्नोमि किमर्थं चेत् मम तादृशः अनुभवः नास्ति परन्तु अन्येषु विषयेषु मम एतद् वर्तते मम उक्तिषु मम विश्वासः वर्तते साधारणतः तथैव इति असंस्कृतज्ञेषु शाखागच्छत्सु अपि तादृशं गाम्भीर्यं ज्ञानगाम्भीर्यं न वर्तते तथा पूर्वजैः सह आप्तिभावना तादृशा दृढा नास्ति इति मम अनुभवः तत्र मम सन्देहः अधिकः नास्ति इति उक्त्वा तत् विषयम् अहं समापयामि अग्रिमं विषयः वर्तते चिन्तयतां मम इदानीं तु अपत्यं नास्ति भविष्ये स्यात् भविष्यति इति मम आशा वर्तते परन्तु यदि तद् भवति तर्हि अत्र प्रवर्धने तस्मै संस्कृतज्ञानपूरणं कियत् कठिनं भवति कियत् सौलभ्याय भवति इति अहं न जानामि अहं तु निश्चयेन संस्कृतेन तेन सह वदामि मम पत्नीमपि वादयामि परन्तु तत् पर्याप्तं वा संस्कृतकुलम् आवश्यकं खलु तद् कुतः प्राप्नुयां प्रायः मया भारतं गत्वा गुरुकुले सः शिक्षितव्यः वा कानिचन वर्षाणि यावत् अथवा सा शिक्षितव्या वा गुरुकुले इति अहं न जानामि तत्तु भविष्याय इदानीं तु केवलम् अङ्कुरः विचारस्य अङ्कुरः कुत्रचित् मनसि बुद्धौ चित्ते स्थापितः पश्यामः तद्विषये किमपि विचारः आगच्छति चेत् अहं वदिष्यामि एवम् उक्त्वा अहं प्रणम्य एतद् चलच्चित्रं समापयामि शुभदिनम् अथवा शुभरात्रि